शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। ओम शांति शांति शांतिः। अयमस्माकं 22तमः पाठः अस्ति। 22 22तमः पाठः अस्ति। अत्र आदौ पारायणं कुर्मः। राधिका भगिनी प्रथमपाठस्य सर्वे श्लोकाः सूक्तिः यद्यत् वर्तते तेषाम् एकवारं कथनं करोतु। कार्याणां कर्मणां पारं यो गच्छति सः बुद्धिमान्। यल्लिङ्गं यद्वचनं याचा विभक्तिः विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्य अपि। चाटुश्लोकः अपि यतोहि परीक्षायां चाटुश्लोकविषये अपि कदाचित् प्रश्नः भवति, अतः चाटुश्लोकस्य अपि पारायणं कुर्मः। यस्य षष्ठी चतुर्थी च विषस्य च विहाय च यस्याहं च द्वितीया स्यात् द्वितीया स्यामहं कथम्। आशायाये दासास्ते दासः सर्वलोकस्य आशा येषां दासी तेषां दासायते लोकः। साधूनां दर्शनं पुण्यं तीर्थभूता हि साधवः तीर्थं फलति कालेन सद्यः साधु समागमः। इदानीं किं कुर्मः इत्युक्ते अद्य आरभ्य तत्र अयं विभागः अस्ति किल, पदसङ्ग्रहः इति। आङ्ग्लपुस्तके पेज् नम्बर् 13 यत्र पठ् धातुः, तदनन्तरं गम् धातुः, पा धातुः, नम् धातुः, तेषामपि पारायणं कुर्मः। तर्हि तत्र राधिका भगिनी भवती करोतु। पठ् धातुः, पठ् टु रीड्। ಯಾವ ಲಕಾರ ಕೃದಂತೆಲ್ಲ ಹೇಳ್ಬೇಕಾ ಮಹೋದಯ? ಬೇಡ, तत्र यानि पदानि लिखितानि, पठति, पठ्यते, पठिष्यति, भवती वदतु। लट् लकारे पठति, लट् लकारे कर्मणि पठ्यते, लृट् लकारे पठिष्यति। तदनन्तरं केवलं लिखितानि रूपाणि उच्चैः पठतु, तेन अलम्। लट् लकार पठति, कर्मणि लट् लकारे पठ्यते, लट् लकारे पठिष्यति, लृट् तव्यत् कृदन्तं पठितव्यम्, अनीयर् कृदन्तं पठनीयं, ता प्रत्यय कर्मणि पठितः पठिता पठितं, तवत्तु प्रत्यय इन् कर्तरि प्रयोगे। पठितवान् पठितवती, शत्रुकृदन्त इन् कर्तरि प्रयोगे। पठन् पठन्ति, ता प्रत्यय पठित्वा, ल्यप् प्रत्यय प्रापट्य, तुमन् प्रत्यय पठितुम्। सम्यक्। इदानीम् एवमेव रूपालक्ष्मी भगिनी गम् धातोः रूपाणि आङ्ग्लग्रन्थे 15 इति पुटसङ्ख्या, आङ्ग्लग्रन्थे 15, कन्नडग्रन्थे 14 वा 16 वा किमपि भवति। रूपालक्ष्मी भगिनी गम् धातुः। नैव, तत्र यानि रूपाणि साक्षात् ग्रन्थे लिखितानि तेषां पठनं करोतु। गम् धातोः गच्छति, गम्यते, गमिष्यति, गन्तव्यं, गमनीयं, गतः, गता, गतं,
गतवान् गतवती गच्छन् गच्छन्ति गच्छन्ति गच्छन् इति तत्र गच्छन्ति दीर्घ दीर्घ ईकारः गच्छन्ति आं महोदय गच्छन् गच्छन्ति गत्वा आगत्य गन्तुम् अग्रे पाधातुः नम् धातुः भवती एव पठतु पाधातोः पिबति पीयते पास्यति पातव्यं पानीयं पीतः पीता पीतः पितः इति न पीतः पीतः पीता पीतं पीतवान् पीतवती पिबन् पिबन्ति पीत्वा अपीय आपीय आकारः आपीय क्षम्यताम् आपीय पातुं नम् धातोः नमति नम्यते नम्स्यति नन्तव्यं नमनीयं नतः नता नतं नतवान् नतवती नमन् नमन्ति गत्वा प्रणम्य नत्वा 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 प्रणम्य नन्तुम् सम्यक् तत्र राधिका भगिनी कूजन्तं राम रामेति अनुवर्तनं करोतु कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् इक्ष्वाकुवंशप्रभवो न रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी यत् त्वगस्ति गतम् यत्त्वगस्थिगतं पापं देहे तिष्ठति मामके प्राशनं पञ्चगव्यस्य दहत्यग्निरिवेन्धनम् अन्तिमं पदं पुनरेकवारं वदतु दहत्यग्निरिवेन्धनम् दहत्यग्निरिवेन्धनम् एकस्वरेण दहत्यग्निरिवेन्धनम् सम्यक् अधुना द्वितीयपाठस्य रूपालक्ष्मी भगिनी सूक्तिः आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः सम्यक् अग्रे चाटुश्लोकः हे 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 रम्ब किमम्ब रोधिषीतः कर्णौ लुटुत्यग्निभूः लुठत्यग्निभूः किन्ते स्कन्दविचेष्टितं मम पुरा सङ्ख्या कुता चक्षुषा कृता चक्षुषाम् कृता चक्षुषां नैतत्तेऽप्युचितं गजास्य चरितं नासं मिमीतेऽम्ब मे नासाम् तावेव आकारः नासाम् चरितं नासां मिमीतेऽम्ब मे तावेवं सहसा विलोक्य हसितव्यग्रा शिवा पातु वः सम्यक् अग्रे समस्याश्लोकः तेन कथितं पुत्र लेखं लिखममाज्ञया न तेन लिखितो लेखः न तेन लिखितो लेखः पितुराज्ञा न लोपिता सम्यक् भगिनी सम्यक् पठितवती धन्यवादाः एकनिमेषम्
अस्तु, इदानीं सुभाषितस्य पठनं कुर्मः। तत्र आदौ अहं पठामि, भवन्तः सम्यक् शृण्वन्तु। मम ध्वनिः पुनश्च चित्रं सम्यक् अस्ति किल? चित्रं न दृश्यते महोदय। इत्युक्ते अहं किमपि न दर्शयामि, मम मुखं दृश्यते किल? न नैव दृश्यते। न दृश्यते। एवं वा? अस्तु, चिन्ता नास्ति। ध्वनिः श्रूयते किल? श्रूयते। सम्यक् श्रूयते। तर्हि सुभाषितं पठामि। अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चति आशापिण्डं। पुनरेकवारं पठामि। तत्र भवन्तः ग्रन्थं पश्यन्तु सम्यक्। अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डम्। अत्र सर्वाणि पदानि नपुंसकलिङ्गे सन्ति, अतः स्मर्तुं सर्वं सरलम् अस्ति। वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चति आशा पिण्डम् इति। तर्हि अर्थं पश्यामः। अङ्गम्, अङ्गं नाम शरीरस्य किमपि अङ्गं, हस्तः वा पादः वा यत्किमपि शरीरस्य अङ्गम्। अङ्गं किम् अभवत्? अङ्गं गलितम्, अङ्गं जीर्णम्। इत्युक्ते अङ्गे शक्तिः नास्ति। एतत्तु वार्धक्यम् अस्ति, वृद्धावस्था। मुण्डं पलितं, मुण्डं नाम मस्तकं, केशाः न सन्ति। मुण्डं कीदृशं? मुण्डं पलितम् इत्युक्ते केशाः न सन्ति, सर्वे अपि केशाः पतिताः। तुण्डं, तुण्डं नाम मुखं, मुखं कीदृशम् अस्ति? दशनविहीनं, दशन नाम दन्तः, दन्तविहीनं, मुखे दन्ताः न सन्ति। इत्युक्ते वृद्धः एव, अङ्गेषु शक्तिः नास्ति, मुण्डे केशाः न सन्ति, मुखे दन्ताः न सन्ति, तथापि कथञ्चित् दण्डं, दण्डः नाम स्टिक्, दण्डं गृहीत्वा वृद्धः याति, याति नाम गच्छति। कुत्र गच्छति नाम जीवनयात्रां करोति इति अर्थः। गच्छति नाम जीवनयात्रां करोति। जीवनयात्रां किमर्थं करोति एषः वृद्धः इत्युक्ते आशापिण्डं न मुञ्चति, मुञ्चति नाम त्यजति। इदानीमपि तस्य आशाः सन्ति। पुत्रस्य किं पौत्रस्य विवाहः, पुनश्च प्रपौत्रः द्रष्टव्यः इति सर्वदा जीवने आशाः भवन्ति एव इति एतत् सुभाषितं वदति। तथा आशाः भवन्ति चेत् तर्हि कदा वा वयं वैराग्यभावं प्राप्नुमः? एतत् सुभाषितं केन लिखितम् अस्ति? कोऽपि जानाति वा? शङ्कराचार्यवर्यः भजगोविन्दस्तोत्रे एतत् सुभाषितम् अथवा एषः श्लोकः अस्ति। अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चति आशापिण्डम्। यदि अस्माकं पुरुषार्थेषु अन्तिमः शाश्वतः पुरुषार्थः अस्ति मोक्षः, यदि सः मोक्षः प्राप्तव्यः चेत् तर्हि आशाः त्यक्तव्याः। यावत् कालम् अस्माकं जीवने आशाः तिष्ठन्ति तावत् कालं वैराग्यं न भवति। यावत् वैराग्यं न भवति तावत् वयं मोक्षस्य प्राप्तिं कर्तुं न शक्नुमः, मोक्षप्राप्तिः न भवति। अतः अत्र भगवत्पादाः आदिशङ्कराचार्याः एवं मानवस्य वस्तुस्थितिं वर्णयति। एतादृशः मानवः
कदा वा त्यजति आशापिण्डं सर्वदा आशाः भवन्ति एव तृष्णा आशा स्पृहा इति डिसैर् इति अर्थः आङ्ग्लभाषया स्पष्टं वा आम् महोदय सरलम् अस्ति अतीव सरलम् अस्ति अतः अग्रे गच्छामः अत्र ग्रन्थे अस्माकं एकैकस्यापि पदस्य अर्थः अस्ति पुनश्च तात्पर्यमपि अस्ति सम्यक् लिखितम् अस्ति भवन्तः स्वतः पठित्वा अवगन्तुं शक्नुवन्ति ओ पलितं नाम क्षम्यतां तत्र अहम् एकं दोषं कृतवान् पलितं नाम केशाः न सन्ति इति न किन्तु श्वेतकेशाः अभवन् इति पलितम् इत्यस्य अर्थः श्वेतकेशाः केशाः एव न सन्ति बाल्ड् इति न किन्तु श्वेतकेशाः इति अर्थः क्षम्यतां तत्र अहम् एकं दोषं कृतवान् अस्तु महोदय पृच्छतु भगिनि मुञ्चति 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 इति क्रियापदमस्ति मुञ्चति इति क्रियापदमस्ति तत्र कः धातुः इति वदामि मुञ्चति सत्यं सत्यं मुच् इति धातुः अहं किञ्चित् लिखित्वा एव दर्शयामि नो चेत् स्क्रीन् शेर् कृत्वा दर्शयामि तदा स्पष्टं भवेत् प्रायः इदानीं दृश्यते वा मुञ्चति इति मुच् धातुः मुच् धातुः कस्मिन् गणे अस्ति तुदादिगणे अस्ति तुदादिः मुच् इत्युक्ते टु फ्री टु लिबरेट मुक्त करना छोड़ना त्याग करना मानवः वृद्धः आशापिण्डं न त्यजति न मुञ्चति डस् नाट् रिलीज डस् नाट् लेट् गो न मुक्त नहीं करता है इति अर्थः अत्र दृश्यते रूपाणि क्षम्यताम् किमर्थम् एवं भवति अस्तु चिन्ता नास्ति दृश्यते वा अत्र मुञ्चति मुञ्चतः मुञ्चन्ति मुञ्चसि मुञ्चतः मुञ्चथ मुञ्चामि मुञ्चावः मुञ्चामः मुच् धातुः अस्ति मुच् धातुः मोक्षणे टु रिलीज टु लेट् गो इति अर्थः अस्तु वा तर्हि अग्रे गच्छामः इदानीं धनानि उभयपदी किम् उभयपदी धातुः अस्ति मुञ्चते इत्यपि रूपम् अस्ति मुञ्चति इत्यपि अस्ति तर्हि मुच् धातुः तुदादिगणः अर्थः प्रधानम् अर्थः अस्ति मोक्षणे उभयपदी धातुः अस्ति एकं सरलं वाक्यं वदामि बालकः क्रीडनकानि न मुञ्चति कदाचित् तथा बालकाः क्रीडनसमये क्रीडकानि ददातु इति कोऽपि पृच्छति चेत् तेन यच्छन्ति अतः बालकाः क्रीडासमये क्रीडनकानि न मुञ्चन्ति पुनश्च नेता अस्माकं नायकाः ये निर्वाचने निश्चिताः नायकाः भवन्ति ते किं मोक्तुं न इच्छन्ति आसन्दान् मोक्तुं न इच्छन्ति तत्रैव उपवेष्टुम् इच्छन्ति एकदा ते आसन्दे उपविशन्ति चेत् पुनः पुनः तस्मिन्नेव आसन्दे अथवा तस्यामेव पदव्यां नद्यां तस्यामेव पदव्यां ते पुनः पुनः उपवेष्टुम् इच्छन्ति अतः आसन्दान् न मुञ्चन्ति के नायकाः तथा अस्तु इदानीं द्वितीयं सुभाषितं पश्यामः अत्र आदौ पठामि पदानि धनानि जीवितं चैव परार्थे प्राज्ञ उत्सृजेत् सन्निमित्ते
वरं त्यागो विनाशे नियते सति इति मूल सुभाषिते एतानि पदानि सन्ति। अत्र सन्धिकार्यम् अत्र किञ्चित् भवति, यथा प्राज्ञः प्राज्ञः प्लस उत्सृजेत्, तत्र विसर्गलोपः भवति, उत्सृजेत्, अतः तत्र प्राज्ञः इति मूलरूपम् अस्ति। एतदेकं। द्वितीयम् अस्ति अत्र सन्धिकार्यम् अस्मिन् भाषे त्यागो, तत्र प्रायः मूलरूपम् अस्ति त्यागः प्लस विनाशे, क्षम्यतां, विनाशे इति अस्ति। तत्रापि सन्धिकार्यं विसर्गस्य लोपः भवति, त्यागः इत्यस्य त्यागो इति भवति। अत्र कः सन्धिः, तत्र कीदृशं परिवर्तनं भवति इत्यादिकम् अग्रे पठिष्यामः। तर्हि अत्र प्राज्ञः उत्सृजेत्, सन्निमित्ते वरं त्यागः विनाशे नियते सति। इदानीम् अर्थम् अवगच्छामः। धनानि नाम अस्माकं सम्पत्, धनं, रूप्यकाणि यत् सर्वम् अस्ति। जीवितं नाम जीवनं, लैफ् च, धनानि जीवितं च। प्राज्ञः, प्राज्ञः इत्यस्य कः अर्थः? बुद्धिमान्। बुद्धिमान्, पंडितः, बुद्धिमान्, बुद्धिमान् अथवा पंडितः, विवेकी, एतानि पर्यायपदानि। क्षम्यतां, विवेकी, विवेकी, पंडितः, बुद्धिमान्। उत्सृजेत्, उत्सृजेत् नाम त्यजेत् अथवा त्यजेत् अथवा दद्यात्, दद्यात्, दादातुः, दद्यात् इति दादातुः विधिलिङ् लकारः, दादातुः विधिलिङ् लकारः। प्राज्ञः किं करोति? अस्मिन् सुभाषिते प्राज्ञः किं करोति इति उक्तम्। प्राज्ञः यदा उत्तमः अवकाशः प्राप्यते तदा प्राज्ञः किं करोति? धनस्य च जीवनस्य च त्यागं करोति। धनं जीवनं सः स्वार्थाय न रक्षति। यदि कोऽपि धनं जीवनं स्वार्थाय रक्षति, अन्ततो गत्वा किं भवति? धनं नष्टं भवति, जीवनमपि नाशं प्राप्नोति। अतः न किमपि प्रयोजनं धनस्य रक्षणं पुनश्च जीवनस्य रक्षणम्। अतः प्राज्ञः बुद्धिमान् किं करोति? जीवनस्य त्यागम् इत्यस्य अर्थः प्राणत्यागम् इति न, जीवनस्य शक्तिः या वर्तते तस्याः शक्तेः प्रयोगः अन्यस्मै समाजाय करोति। नैव नैव अहं किमपि न करोमि, मम शक्तिः नश्यते इति तथा सः स्वार्थपरः न भवति इति अत्र अर्थः। यदा उत्तमः अवकाशः अस्ति, यदि सः स्वीकर्ता उत्तमः अस्ति, अवश्यं बुद्धिमान् प्राज्ञः दानं करोति, धनस्य वा भवतु स्वजीवनस्य वा भवतु। इदानीं कश्चन सैनिकः अस्ति, इदानीं सीमायाः रक्षा कर्तव्या, तत्र शत्रवः आक्रमणं कुर्वन्ति। यदि सः बुद्धिमान् अस्ति तर्हि स्वप्राणानपि सः न रक्षति, देशरक्षार्थं स्वप्राणत्यागं कृत्वा सः युद्धं करोति। तस्मात् सः किं कीर्तिं प्राप्नोति, शाश्वतीं कीर्तिं प्राप्नोति, शाश्वतं यश प्राप्नोति। सः महान् भवति जनानां हृदयेषु। किन्तु सः नैव नैव अहं मम जीवनस्य रक्षणं करोमि, शत्रुः यत्किमपि करोतु इति चिन्तयति चेत्
सः तु अपकीर्तिमेव जीवने अग्रे प्राप्स्यति। अत्र स्पष्टं वा? कोऽपि प्रश्नः अस्ति वा? अस्मिन् सुभाषिते एकवारं भवन्तः अपि स्वग्रन्थकारं पठन्तु किमस्ति। महोदय, उत्सृजेत् पदस्य लट्लकाररूपं किम्? कस्य पदस्य लट्लकाररूपम्? उत्सृजेत्। तत्र सृजति, उत्सृजति इति भवति। उत्सृजति। भगवद्गीतायाम् एकः श्लोकः अस्ति किल, यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजामि अहम्। तत्र केवलं सृजामि इति अस्ति। तत्र सृजामि अहं नाम सृष्टिं करोमि। सृजामि इत्यर्थः सृष्टिं करोमि, किन्तु उत्सृजति नाम ददाति इत्यर्थः। उत्सृजति। उत् लप् प्रयोगः महोदय। किम्? उत् पदं लप् प्रयोगः नैव नैव, अत्र उत् इति उपसर्गः अस्ति। उत् इति उपसर्गः। उत् इति उपसर्गः पुनश्च सृज् इति धातुः। मेघना भगिनी, प्रश्नः अस्ति वा? सति इति किं? सति शब्दस्य भवन्तः प्रवेशस्तरे सति सप्तमी इति प्रयोगं पठितवन्तः वा? नो। Have you studied सति सप्तमी? नो। तर्हि परिचयग्रन्थे अस्ति वा सति सप्तमी इति? परिचयग्रन्थे नास्ति। तर्हि प्रवेशग्रन्थे सति सप्तमी अवश्यं भवेत्, किन्तु नास्ति। अस्तु, चिन्ता नास्ति। प्रवेशे न भवति। तर्हि सरलतया किञ्चित् अत्र वदामि। जनकः नाम पिता इति अर्थः। जनकः गतः, गृहात् गतः। जनकः गृहात् गतः। अत्र आवरणे यदा इति लिखामि। यदा जनकः गृहात् गतः तदा पुत्रः गृहम् आगतः। एतद् वाक्यद्वयं स्पष्टं वा? पुत्रः गृहम् आगतः। पुत्रः गृहं कदा आगतः? यदा जनकः गृहात् गतः। किन्तु अत्र वाक्यद्वयम् अस्ति। एतदेकं वाक्यं, द्वितीयं। प्रश्नः अस्ति वा? नास्ति। इदानीं वाक्यद्वयमपि एकेन वाक्येन वदामः। वाक्यद्वयमपि एकेन वाक्येन वदामः। पुनश्च यदा तदा इत्यस्य प्रयोगं न कुर्मः। तर्हि वाक्यं कथं भवति? जनके इति सप्तमी विभक्ति रूपं किल? 7 इति लिखामि। जनके गृहात् गते, गते इत्यपि सप्तमी विभक्ति रूपं। जनके गृहात् गते पुत्रः गृहम् आगतः। इति एकमेव वाक्यमत्र। अस्य वाक्यस्य कः अर्थः? समानः अर्थः। यदा जनकः गृहात् गतः तदा पुत्रः गृहम् आगतः इत्येव अर्थः अस्य वाक्यस्य। किन्तु यदि एकेन वाक्येन एतद् लेखनीयं चेत् अत्र सप्तमी विभक्तेः प्रयोगः क्रियते। जनके गते पुत्रः गृहम् आगतः।
same meaning, but way to tell it is by using the saptami vibhakti. Here saptami vibhakti is not in the sense of in father, in going itina. Janake gate putrah gruham agata nama, when father went, son came iti artha. अस्तु इति एकम् उदाहरणम् अपरम् उदाहरणमपि अहम् अधः लिखित्वा बोधयामि। माता भवतु नाम माता माता पाकं शिशुः रोदिति। रोदिति इत्यस्य कः अर्थः? क्रन्दनं रोदनं करोति इति अर्थः। रोदनं करोति। अत्र कुर्वती इति कीदृशं रूपम् अस्ति? कः प्रत्ययः? शत्रुकृदन्त यथा स्त्रीलिङ्गे अस्ति शत्रुप्रत्ययः स्त्रीलिङ्गे अस्ति। अस्य वाक्यस्य कः अर्थः? माता पाकं कुर्वती अस्ति। मदर इज डूइंग कुकिंग, शी इज एंगेज्ड इन कुकिंग। एट दैट टाइम मदर इज एंगेज्ड इन कुकिंग, चाइल्ड इज क्राइंग। तर्हि यदि एकेन वाक्येन लेखनीयं चेत् माता इत्यस्य सप्तमी विभक्ति रूपं किं भवति? मातरि। सम्यक्, मातरि। पाकं तथैव भवतु, द्वितीया विभक्ति रूपं तथैव भवतु। कुर्वती इत्यस्य सप्तमी विभक्ति रूपं किं भवति? नदी। कुर्वती कुर्वत्यां। सम्यक्, कुर्वत्यां। माता पाकं कुर्वत्यां, शिशुः रोदिति। शिशुः रोदिति। अस्य वाक्यस्य कः अर्थः? यदा माता पाकं करोति कुर्वन् अस्ति तदा एव कुर्वती अस्ति। कुर्वन् इति पुल्लिङ्गं भवति। कुर्वती अस्ति तदैव शिशुः रोदिति। सम्यक्। तर्हि अत्र सप्तमी विभक्तिः मातरि, अत्रापि सप्तमी विभक्तिः मातरि। इदानीम् उदाहरणद्वयमपि पश्यामः। कः भेदः इति अवगन्तुं प्रयत्नं कुर्मः। प्रथमे उदाहरणे आदौ जनकः गच्छति, तदनन्तरं पुत्रः आगच्छति। यतोहि अत्र गतः इति तप्रत्ययः अस्ति। तप्रत्ययः भूतकालं वदति। भूतकालः इत्युक्ते पिता गृहात् गच्छति, किञ्चिदनन्तरं पुत्रः गृहम् आगच्छति। यतोहि अत्र भूतकालः गतः आगतः इति अस्ति। अत्र शत्रुप्रत्ययः अस्ति। शत्रुप्रत्ययः अस्ति चेत् वर्तमानकालः। यदा माता पाकं करोति, पाककार्यसमये सा पाकं कुर्वती अस्ति, तदैव शिशुः अपि रोदनं करोति। अतः मातुः चिंता भवति, अहं पाककार्यं करोमि वा शिशोः समीपं गच्छामि वा इति मातुः महती चिंता भवति। एतादृशं यदा कार्यद्वयमपि एकदा एव अथवा एकस्मात् अनन्तरं किञ्चित् अनन्तरं भवति,
तदा सप्तमी विभक्तेः प्रयोगः क्रियते। अस्य एव प्रयोगस्य नाम अस्ति सति सप्तमी इति। सप्तमी। कः प्रश्नः? वर्तमानकाले present, but this is present continuous, right? आमामां. So I am just indicating that it is in present. Yes, you are right. Present continuous. Okay. Sati Saptami. Okay. Sati Saptami. But see, what I want to tell is Sati Saptami can be some action is going on, and at the same time another action is going on. That is like Vartamana Kala. Or an action got over and another action just happened after that. Almost like simultaneous. Janaka went out of the house and then Putra came in. So Janaka's exit got completed. Then Putra's entry happened. So Sati Saptami can happen in Bhutakala or Vartamana Kala. ಧನ್ಯವಾದ. ಅಂದ್ರೆ ಇದು ಪ್ರಯೋಗ ಸಿಂಪಲ್ ಸೆಂಟೆನ್ಸ್ ಇಂದ ಕಾಂಪ್ಲೆಕ್ಸ್ ಸೆಂಟೆನ್ಸ್ ಅಥವಾ ಕಾಂಪೌಂಡ್ ಸೆಂಟೆನ್ಸ್ ಮಾಡೋದಕ್ಕೆ ಹೆಲ್ಪ್ ಆಗುತ್ತೆ. ಇಲ್ಲ, ಇವಾಗ ಇಲ್ಲಿ 2 ಸೆಂಟೆನ್ಸಸ್ ಆಯ್ತು. ಜನಕಃ ಗೃಹಾತ್ ಗತಃ, ಪುತ್ರಃ ಗೃಹಂ ಆಗತಃ. ಇಲ್ಲ ಅಂದ್ರೆ ನಾವು ಯದಾ ಜನಕಃ ಗೃಹಾತ್ ಗತಃ ತದಾ ಪುತ್ರಃ ಗೃಹಂ ಆಗತಃ. ಅಂದ್ರೆ ಇಲ್ಲಿ 4 + 4 8 ಅಷ್ಟಪದಾನಿ ಸಂತಿ. किन्तु अस्मिन् वाक्ये कति पदानि सन्ति? जनके गृहात् गते पुत्रः गृहम् आगतः. 6 पदानि सन्ति. So 2 ಪದ we have saved 2 words. ಸೊ ಒಂದೇ ವಾಕ್ಯದಲ್ಲಿ ಬರಿಬೇಕಂದ್ರೆ ಇವಾಗ ಶ್ಲೋಕಗಳಲ್ಲಿ ಛಂದಸ್ ಅನುಸರಣೆ ಮಾಡಬೇಕು. ಯದಾ ತದಾ ಅಂತ ಯೂಸ್ ಮಾಡ್ಬಿಟ್ರೆ 4 ಅಕ್ಷರಗಳು ಹೊಟ್ಟೋಯ್ತು. ತತ್ವವನ್ನು ತಿಳಿಸ್ಬೇಕು, 4 ಅಕ್ಷರ ಕೈಯಿಂದ ಹೊಟ್ಟೋಯ್ತು ಅಂದ್ರೆ ಕಷ್ಟ ಆಯ್ತಲ್ವಾ? ಅದಕ್ಕೋಸ್ಕರ ಸತಿ ಸಪ್ತಮಿ ಪ್ರಯೋಗವನ್ನು ಮಾಡಿದ್ದಾರೆ. ಈಗ ಇದೇ ದೃಷ್ಟಿಯಿಂದ ಇನ್ನೊಮ್ಮೆ ಒನ್ಸ್ ಮೋರ್ ವಿತ್ ದ ಸೇಮ್ ಐಡಿಯಾ ಲೆಟ್ ಅಸ್ ಟೇಕ್ ಅ ಲುಕ್ ಅಟ್ ದಿ ಶ್ಲೋಕಃ. ಇದಾनीम् ಅಹಂ ಅನ್ವಯ ರೂಪೇಣ ಲಿಖಾಮಿ. ಪ್ರಾಜ್ಞಃ इदानीं किञ्चित् परिवर्तनं करोमि. यदा विनाशः नियतः यदा विनाशः नियतः अस्ति तदा प्राज्ञः धनानि उत्सृजेत्. सम्यक् वा? विनाशः नियतः. नियतः इत्यस्य अर्थः अस्ति ग्यारंटी, कन्फर्म्ड. नियतः इत्यस्य कः अर्थः? कन्फर्म्ड, ग्यारंटी. विनाशः नियतः अस्ति इति कन्फर्म्ड. तदा प्राज्ञः बुद्धिमान् किं करोति? धनानि उत्सृजेत्. पुनः तत्र धनस्य रक्षणं कर्तुं सः प्रयत्नं न करोति. सः रक्षणं कर्तुं प्रयत्नं करोति चेदपि धनमपि नष्टं भवति. तर्हि सः मूर्खः, सः प्राज्ञः न भवति. इदानीम् अस्य वाक्यस्य सति सप्तमी प्रयोगं कुर्मः. विनाशे नियते प्राज्ञः धनानि उत्सृजेत्. अवगतं वा मित्राणि? सति विषये पुनः अग्रे वदामि. सति विषये अग्रे वदामि. सति विषयम् अधुना त्यजन्तु. अवशिष्टं विषयं स्पष्टं वा? विनाशे नियते.
विनाशः इति प्रथम, अत्र अहं सप्तमी विभक्ति, नियते सप्तमी, नियते विनाशः नियतः अस्ति, विनाशः ग्यारण्टी अस्ति, विनाशे नियते प्राज्ञः धनानि उत्सृजेत् इति कंडीशन नंबर 1. किन्तु प्राज्ञः कंडीशन नंबर 2 अपि पश्यति. किं तत् कंडीशन 2 इत्युक्ते यदा इति अहं ब्रैकेट मध्ये लिखामि. सन्निमित्तम् इत्यत्र सन्धिः अस्ति. सत् प्लस निमित्तम्, निमित्तम्. यदा सत् निमित्तम् अस्ति, यदा सत् निमित्तम् अस्ति, सत् नाम गुड रीजन, जस्टिफायबल रीजन, राइट पर्पस. सत् निमित्तम् अस्ति, असत् नास्ति, सत् अस्ति. तदा प्राज्ञः किं करोति? धनानि, धनानि नाम जीवितमपि, अहं केवलम् एकं लिखामि अत्र उदाहरणार्थं, धनानि उत्सृजेत्. इदानीं सति सप्तमी प्रयोगः कर्तव्यः चेत् वाक्यं कथं किं भवति? अत्र एतत् प्रथमा विभक्तौ अस्ति. अस्य सप्तमी विभक्ति रूपं किं भवति? सन् निमित्ते. निमित्तम् अस्ति, फलं निमित्तं, सन्निमित्ते फले, सप्तमी विभक्ति एकवचनं. सन्निमित्ते प्राज्ञः धनानि उत्सृजेत्. इदानीम् एतद्द्वयमपि योजयन्तु. Now we will combine both these sentences. Okay, both these sentences, if you combine, so it will come vinashe niyate sannimitte prajnah dhanani utsrujet. So he will give away, he will do the tyaga, he will do tyaga provided there is a right opportunity, and when he knows for sure that in the end if destruction is around the corner. Is it clear? So how it came? So I have broken down it into 2 sati saptami and then I have combined. Now I am left with having to tell you what is this sati. Sati, okay. What is sati? You all know as dhatuh? Asti. What is the latlakara rupani? Asti. Asti. Then Santi. Santi. Very good. Now we will do as dhatuh plus shatru pratyayah. In pullinga what we will get? Gam dhatuh plus shatru pratyaya. In pullinga what will you get? Gachan. Gachan. Very good. As dhatuh plus shatru pratyaya. In pullinga you will get san. Santi is here, no? We know, no? How to get shatru pratyaya rupam? Take the bahuvachanam rupam and remove the ti. You will get san. Like how gacchati, gacchataha, gacchanti, no? In bahuvachanam it is gacchanti. So if you want the shatru pratyaya rupam, remove the ti from the bahuvachanam rupam. You will get gacchan. Similarly, as dhatuhu, you will get shatru pratyayantam rupam san. Now in all of your minds, what is the meaning of this sun? You will be asking. So asti is what? Is. So sun is something like being. Being means not human being. Being. Exist. Being.
So now I will give you in Vakya Prayogaha. Then you will understand. छात्रः दुःखितः सन् भोजनं न खादितवान्. Did you understand this sentence? Chatrah dukkitah san bhojanam na kaditavan. Being sad, the student did not eat the food. You want one more example? Yes, sir. Okay, we'll take one more example. Arjunaha, oh sorry, I'll use the same color so that no confusion. Shall I do one Bahuvachanam? Sun. Wait, first we will do Ekavachanam only. Why simply confuse? Arjunaha. Krishna, I'll add one Visheshanam Padam. Krishna Snehitaha Arjunaha. Krishna Snehitaha Arjunaha. Kruddaha San. Krishna Snehitaha Arjunaha. Kruddaha San. Bhashanam na karoti. What is the meaning? Being angry. Krishna Sahitah Bhashanam na karoti. Arjuna, who is the friend of Krishna, being angry is not speaking. ಅಲ್ಲಿ ವಿಶೇಷಣ ಪದಮೇವ ಅಗತ್ಯಂ ವಾ ಮಹೋದಯ? ನೀವೇನ್ ಕೇಳ್ತಿದ್ದೀರಾ? ಇದು ಅರ್ಜುನನ್ ಬಗ್ಗೆನೇ ಹೇಳ್ತಿರೋದಲ್ವಾ, ಅದಕ್ಕೋಸ್ಕರ ಇದನ್ನು ಪ್ರಥಮ ವಿಭಕ್ತಿ ಏಕವಚನದಲ್ಲೇ ಇರುತ್ತೆ. ಆಯ್ತಾ? ಕೃಷ್ಣ ಸ್ನೇಹಿತ ವಿಶೇಷಣ ಇರ್ಲೇಬೇಕು ಅಂತ ಅಲ್ವಾ? ಇಲ್ಲ, ನಾನ್ ಸುಮ್ನೆ ಸೇರಿಸಿದೆ. ಕೃಷ್ಣ ಸ್ನೇಹಿತ ವಾಕ್ಯ ನಿಮ್ ಇರ್ಲಿ ಅಂತ. ಕೃಷ್ಣ ಸ್ನೇಹಿತ ಅರ್ಜುನ ಕ್ರುದ್ಧಃ ಸನ್ ಭಾಷಣಂ ನ ಕರೋತಿ. ಆಯ್ತಾ? ಈಗ ಯಾರೊಂದಿಗೆ ಅಂತ ಆಗತ್ತೆ ಸರ್ ಅದು? ಯಾರೊಂದಿಗೆ ಅಂತ ಕನ್ನಡದಲ್ಲಿ ಹೆಂಗ್ ಹೇಳ್ಬೇಕು ಅಂತ ನಿಮ್ಮಲ್ಲೇ ಯಾರಾದ್ರೂ ಒಂದು ಹೆಲ್ಪ್ ಮಾಡಿ. ವಿತ್ ಹೂಮ್ ಅಂತ ಅಂದ್ರೆ ಲೈಕ್ ಕೃಷ್ಣ ಸ್ನೇಹಿತ ಅರ್ಜುನನು ಕುಪಿತಗೊಂಡಿ ಅದರಿಂದ ಭಾಷಣ ಮಾತಾಡ್ತಿಲ್ಲ ಅಂತ ಅಲ್ವಾ ಸರ್? ಇಲ್ಲ. Is it the same translation? Friends, you only have to help me. If you remove sun, how will you tell in Kannada? With sun, how will you tell in Kannada? ಅರ್ಜುನ ಕೃಷ್ಣ ಸಹಿತನಾದ ಅರ್ಜುನನು ಕೋಪಗೊಂಡವನಾಗಿ ಮಾತನ್ನು ಆಡುತ್ತಿಲ್ಲ. Now remove sun and tell. Remove that being. ಕೃಷ್ಣ ಸ್ನೇಹಿತನಾದ ಅರ್ಜುನನು ಕುಪಿತನಾಗಿ ಮಾತನ್ನು ಆಡುತ್ತಿಲ್ಲ. That is that subtle, ಸ್ವಲ್ಪ ಸೂಕ್ಷ್ಮವಾಗಿ ಭೇದ ಇದೆ. ಅರ್ಥ ಆಯ್ತಾ ರೂಪಲಕ್ಷ್ಮಿ ಬಗ್ಗೆನೇ? ಅದು ಓದ್ತಾ ನಮ್ಗೆ ಅರ್ಥ ಆಗುತ್ತೆ. ಈಗ ಈ ಸನ್ ಅನ್ನೋದು ಬೀಯಿಂಗ್ ಅಂತ, ದುಃಖಿತನಾಗಿ, ಮಗು ದುಃಖಿತನಾಗಿ ಊಟ ಮಾಡಿಲ್ಲ ಇತಿ ಅರ್ಥ. ಇದಾನೀಂ
अत्र अहं किञ्चित् परिवर्तनं न करोमि, किञ्चित् अधिकं योजयामि। किं करोमि? छात्रः दुःखितः सन् भोजनं न खादितवान्। अत्र अहं लिखामि अध्यापिका आगच्छति। कदा अध्यापिका आगच्छति? यदा छात्रः दुःखितः सन् भोजनं न खादितवान् तदा अध्यापिका आगच्छति। इदानीम् एकेन वाक्येन वदामः। अत्र किं किं पदं प्रथमा विभक्तौ अस्ति? छात्रः। दुःखितः का विभक्तिः? प्रथमा। सन् का विभक्तिः? प्रथमा। भोजनं का विभक्तिः? द्वितीया। खादितवान् का विभक्तिः? प्रथमा। सति सप्तम्यलि नियम एनु प्रथमा विभक्तिः सप्तमी विभक्तिः भवति। तर्हि इदानीं लिखामः, किञ्चित् न्यूनीकृत्वा दर्शयामि। एकैकं वदन्तु। छात्रः इत्यस्य किं भवति? छात्रे। उत्तमं। छात्रे। दुःखिते। सन् इत्यस्य सप्तमी विभक्तिरूपं सति। छात्रे दुःखिते सति भोजनमेव भवति। भोजनं न खादितवान् सप्तमी विभक्तिरूपं किम्? खादितवती। छात्रे दुःखिते सति भोजनं न खादितवती अध्यापिका आगच्छति। एतत् सति सप्तमी प्रयोगः। अत्र एतत् सति सप्तमी प्रयोगस्य उदाहरणम् एतद् वाक्यम्। छात्रे दुःखिते सति भोजनं न खादितवती। यदा छात्रः दुःखितः सन् भोजनं न खादितवान् तदा अध्यापिका आगच्छति। तदेव एकवाक्येन कथनार्थं सति सप्तमी प्रयोगः क्रियते। तस्य नाम किमर्थं सति सप्तमी इति? सति इति शब्दस्य प्रयोगः भवति, पुनश्च सप्तमी विभक्तेः प्रयोगः भवति। अतः सति सप्तमी इति अस्य नाम वर्तते। इदानीं पुनः मूलश्लोकं पश्यन्तु। विनाशः नियतः सन् इति पूर्वमासीत्। तत्र सति सप्तमी प्रयोगः। विनाशे नियते सति। When destruction is sure to come and when there is a right opportunity, then it is better to sacrifice money. Better than what? It is not written directly in the shloka. Better than trying not to spend it. Iti artha. अस्तु, धन्यवादः। धन्यवादः। सन् इति शब्दस्य सप्तमी विभक्तौ सति इति भविष्यति। आमाम्, एकवारं पुनः अहं सन् इति शब्दस्य एव सर्वाणि रूपाणि एकवारं दर्शयामि। सन् कुत्र अस्ति? सन् सत् तदेव अत्र अस्ति। सन् सत् इति शब्दः पुल्लिङ्गे सन् इति भवति। तत्र सप्तमी विभक्तिरूपं दृश्यते वा? अत्र सति। किन्तु सत् इत्यस्य अन्ये अपि अर्थाः सन्ति। वयं किम् अर्थं स्वीकुर्मः? अस्ति, ఈజ్, बीइंग इति अर्थं स्वीकुर्मः। किन्तु अपरः अपि कश्चन विशिष्टः अर्थः अस्ति सत् इत्यस्य। सत् इत्यस्य अर्थः अस्ति सत्यं, ट्रुत्, सत्यम् इति अर्थः। सन्, सन्तौ, सन्तः
सन् सन्तौ सन्तः प्रथमा विभक्तेः रूपाणि सन् सन्तौ सन्तः। इदानीं भवता आङ्ग्लभाषया वदन्तु सन्त् इत्यस्य कृते किं पदमस्ति? संत महाराज, संत तुलसीदास, सेंट तद् सेंट इति पदं संत इति पदतः एव आगतम्। हिंदी भाषया वयं वदामः संत तुलसीदास, संत त्यागराज। संत इति किं? सत्यम् इत्यस्यैव आदरेण बहुवचनस्य प्रयोगः सन्तः इति। We use that plural for elders, no? In some languages, there is a habit of using plural and not singular. For example, if some guru comes, we will not say guruhu agacchati. One guru only will come, but we will say guravaha agachanti. That is, some places that kind of a usage is there. There is no disrespect in using ekavachanam, but in some places it is there. For example, in Sringeri, when they are addressing the Pitadhipati, they will say Vidhushekara Swaminaha Bharati Tirtha Guravaha Bahuvachanam Santaha Santaha Tulasidasaha Santaha Tyagarajaha. So that Sant is nothing but Sat इति शब्दस्य बहुवचनं रूपं सन्तः इत्युक्ते सत्यं। तत्र सत्यम् इति अर्थः। किन्तु अत्र अस्माकं सत्यं एटर्नल ಅಂತ ಕೂಡ ಆಗುತ್ತೆ ಸರ್? सत्यं ट्रुत्। सत्यं नाम यस्य नाशः नास्ति, यस्य जन्म नास्ति, सर्वदा यद् वर्तते तदेव सत्यं। सत्यं। सूर्यः अपि सत्यः नास्ति, यतोहि सूर्यस्यापि कदाचित् मरणं भवति। ईश्वरः एव सत्यः, सः एव शाश्वतः। अन्यत् सर्वं तदेव वदति किल, जगन्मिथ्या सत्यं शिवम्। जगन्मिथ्या ब्रह्म वाक्यं जगन्मिथ्या ब्रह्म सत्यं। ब्रह्म सत्यं। जगत् सर्वं मिथ्या, ब्रह्म एव सत्यम् इति तत्र एटर्नल पर्मनेंट ट्रू इति अर्थः। किन्तु अत्र अस्माकं चर्चायां सन् नाम ईस् बीइंग इति अर्थः। किंचित एटलीस्ट लिटिल अंडरस्टैंडिंग गॉट व्हाट इज दिस सती कांसेप्ट? यस महोदय। क्विकली ऑन योर प्रश्नः अस्ति वा? सन्निमित्ते इति शब्दस्य सन् इति अहं सन् इति उपसर्गः अस्ति खलु तत्र? कुत्र? सन्निमित्ते। नैव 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 तत्र उपसर्गः नास्ति। सन् सन् तत्र पदद्वयम् एवम् अस्ति। सत् सत् निमित्तम् इति आदौ आसीत्। सत् निमित्तम्। सत् निमित्तम् इत्यस्यैव अत्र सन्धिकार्यं भवति, तकारस्य नकारः भवति, तर्हि सन्निमित्तम्। सन्निमित्तम् इति एकपदम् अभवत्। इदानीं सन्निमित्तम् एक इति प्रथमा विभक्तौ, अस्य सप्तमी विभक्ति रूपं भवति सन्निमित्ते। आं महोदय। स्पष्टं वा? अत्र उपसर्गः नास्ति। एतदेकं पदम्, एतदेकं पदं, पदद्वयमपि मिलित्वा एकं नूतनं पदं भवति। अस्य नाम एव समासः इति। परिचयस्तरे समासविषयः नास्ति, समासविषयः कोविदस्तरे आगच्छति, तदापि किञ्चित् परिचयः भवतु। एतद् नूतनम् एकमेव पदमस्ति, सन्निमित्तम् इति एकं पदम्। अस्य पदस्य एव सप्तमी विभक्तिरूपम् अस्ति सन्निमित्ते। यदि पदद्वयमेव, if we were not going to combine it to make one word, then sat nimittam would have become sati nimitte.
This is extra knowledge only. Okay. Now please go back to your book. After this shloka, some small description is given with line by line meaning, etc. Just go through for this particular shloka. तत्र अधः तात्पर्यमपि लिखितमस्ति. एकवारं तात्पर्यमपि पठतु. हण स्वतः पठैः पठनं न आवश्यकं. मनसि एव पठन्तु एकवारं. तस्य अवगमनं भवतु इति मम इच्छा. पुनश्च तत्र अन्वयः अपि लिखितः अस्ति. भवन्तः एतद् अभ्यासकार्यं इत्युक्ते यदा अस्माकं पाठः भानुवासरे पुनः भविष्यति तदा अहं पृच्छामि. मूलसुभाषितं पश्यन्तु, अत्र अन्वयं पश्यन्तु. कथं तत्र पदानां स्थानं परिवर्तितम् अस्ति. एकवारम् उभयं मूलसुभाषितम् अन्वयं सम्यक्तया उभयम् अपि भवन्तः पश्यन्तु. भानुवासरे पुनः अन्वयस्य विषये चर्चां करिष्यामः. तद् अभ्यासकार्यम् अस्ति. अस्तु, अग्रे गच्छामः वा? आं महोदय. इदानीम् अत्र कति नूतनानि क्रियापदानि सन्ति? गणनां कुर्वन्तु. पदसङ्ग्रहः कति पदानि सन्ति तत्र? कति नूतनानि क्रियापदानि? आं तत्र इत्युक्ते कति नूतनाः धातवः? 8 वा? खाद्, खाद् इति प्रथमं. द्वितीयं हर्. एवं कति सन्ति अस्मिन् पाठे? 1 द्वे 2 3 त्रीणि चत्वारि 5 पञ्च षट् सप्त. सप्त कुत्र? दृश्. तदनन्तरं किमपि नास्ति किल? दृश्येव धातौ अस्ति महोदय. कन्नडपुस्तके पा इति ओ, पा अपि अस्ति वा? अतः मम ग्रन्थे नास्ति. चिन्ता नास्ति. तर्हि 7 नूतनाः धातवः सन्ति. एतेषां 7नामपि अभ्यासं कुर्मः, किन्तु किञ्चित् भिन्नतया कुर्मः. अहम् आदौ अत्र लिखामि खाद्, तदनन्तरं लिखामि हर्, तदनन्तरं लिखामि निन्द्, निन्द्, तदनन्तरं लिखामि नी, तदनन्तरं क्रीड, तदनन्तरं दृश्. अहं 6 एव लिखामि अत्र, चिन्ता नास्ति. अत्र लट् इति लिखामि. अद्य पाठे के सन्ति? एकवारं पश्यामि. अत्र 6 जनाः सन्ति. अस्तु, तर्हि नागरत्ना, मेघना भगिनी आगतु. अस्तु, इदानीं नागरत्ना भगिनी. अत्र 6 धातवः लिखिताः. एकैकस्य अपि धातोः लट्लकाररूपं वदतु. लट्लकाररूपं किं भवति? लट्लकार खाद्. किं भवति अत्र? अहं खादामि. आदौ तत्र प्रथमपुरुषस्य एकवचनं रूपं वदतु. तदनन्तरं सर्वेषां रूपाणि वदतु. तदनन्तरं वाक्यरचनायाः अभ्यासं कुर्मः. प्रथम एकवचनम् उत्तमपुरुष खादामि. प्रथमपुरुषस्य रूपमेव वदतु. खादति. खादति. एकमेव रूपं. प्रथमपुरुषः एकवचनं. हर्. खादति. हरति. उत्तमं. निन्द्. निन्दति. नी. न जानामि.
नी इति नयति नयति हा नयति नयति क्रीडति क्रीडति दृश्य क्रीडति दृश्यति पश्यति ओ ओ पश्यति हा दृश्यति धातुः किन्तु धातु, लट् लकारे पश्यति पश्यति इति हा भवति। पश्यति इदानीं किमपि वाक्यं रचयतु। खादति खादति इति प्रथमपुरुषस्य रूपम् एव प्रयुज्य वाक्यरचना इति मास्तु। खादामि खादामः किमपि रूपं लट् लकारे प्रयुज्य वाक्यं रचयतु। अहं भोजनं खादामि। उत्तमम्। इदानीं हर् धातुः एकं वाक्यम्। अहं चिन्ता नास्ति। निन्द सः बहु निन्दति। उत्तमं। नी नयति अहं नयामि। किं भवति नयति? भवति किं नयति? किं वस्तु नयति भवति? पुस्तकं। भवती पुस्तकं कुत्र नयति? शालाम्। उत्तमं। तर्हि पूर्णं वाक्यम् अहं पुस्तकं शालां नयामि। उत्तमम्। अग्रिमं पदं क्रीडति अहं अद्य न क्रीडामि। उत्तमम्। अन्तिमं पदं सः मम मुखं पश्यति। कः सः? अस्तु। इदानीं मेघना भगिनी लृट् लकारः लृट् इत्युक्ते भविष्यत्कालः किं भवति? खादिष्यति हरिष्यति निन्दिष्यति नेष्यति। अत्र किञ्चित् भिन्नमस्ति। नेष्यति क्रीडिष्यति द्रक्ष्यति द्रक्ष्यति द्रक्ष्यति। वाक्यरचनां करोतु। अहम् अल्पाहारं खादिष्यामि। सः मम पुस्तकं हरिष्यति। ते तां निन्दिष्यन्ति। उत्तमम्। अध्यापिका बालकान् कृते वस्तूनि कृते नेष्यति। when you say कृते when you use कृते should use षष्ठी। बालकानां कृते वस्तूनि नेष्यति। उत्तमं वाक्यं। श्वः बालकान् न क्रीडिष्यन्ति। वाक्यस्य परिशीलनं करोतु। बालकान् वा बालकाः न क्रीडिष्यन्ति। बालकाः न क्रीडिष्यन्ति। द्रक्ष्यति
श्वः मम मित्रं चलचित्रणं द्रक्ष्यति चलच्चित्रम् अथवा चलनचित्रम् चलनचित्रं द्रक्ष्यति उत्तमम् इदानीं समयः अस्ति किं कुर्मः इदानीम् अत्र कस्य प्रयोगं कुर्मः इत्युक्ते क्तवतु क्तवतु कृदन्तं कृत् प्रत्ययः क्तवतु प्रतिभा भगिनी एतेषां क्तवतु प्रत्यय अन्तरूपाणि वदतु प्रत्ययान्तरूपाणि वदतु एतेषां अस्तु महोदय खादितवान् स्त्रीलिङ्गे अपि वदतु खादितवती कृतवान् अत्र हृतवान् इति भवति हृतवान् अथवा वति साधु निन्दितवान् निन्दितवती नीतवान् नीतवती क्रीडितवान् क्रीडितवती दृष्टवान् दृष्टवती वाक्यानि एकवाक्यम् एव खलु पुल्लिङ्गे वा स्त्रीलिङ्गे वा एकस्य क्रियापदस्य कृते एकं वाक्यं खादितवान् वा खादितवती गणेशः सर्वान् मोदकान् खादितवान् मोदकान् इदानीं मम मनसि प्रश्नः अस्ति कः सः प्रश्नः मोदकशब्दस्य किं लिङ्गम् इति पुल्लिङ्गः खलु महोदय मोदकः वा मोदकं वा इति मम मनसि प्रश्नः अस्ति झटिति अत्र पश्यामि मोदकशब्दस्य लिङ्गं पुल्लिङ्गे अपि अस्ति नपुंसकलिङ्गे अपि अस्ति अतः चिन्ता नास्ति मोदकानि वा मोदकान् वा उभयता अपि साधुः किं कः अर्थः मोदकपदस्य कः अर्थः मोदयति आनन्दयति इति मोदकः आनन्दं ददाति इति मोदकः इति तस्य व्युत्पत्त्यर्थः अस्ति भवतु उत्तमं वाक्यम् अग्रे श्रीकृष्णः रुक्मिणीं कृतवान् पुनः अन्यत् वदामि नैव सम्यक् एव अस्ति सम्यक् अस्ति किन्तु तत्र विभक्तिं श्रोतुम् इच्छामि श्रीकृष्णः डैश् कृतवान् रुक्मिणीं द्वितीया विभक्तिः रुक्मिणीं कृतवान् उत्तमं वाक्यम् अर्जुनस्य सामर्थ्यं निन्दन्ति निन्दन्ति इति लट्लकारः अत्र निन्दितवन्तः के निन्दितवन्तः अर्जुनस्य सामर्थ्यं यदि सः युद्धं न करोति तर्हि कः के हू all criticized Arjuna's सामर्थ्यं के अर्जुनस्य सामर्थ्यं निन्दितवन्तः अहिताः निन्दितवन्तः अर्जुनस्य अहिताः अर्जुनस्य अहिताः means those who are not having means who are not concerned about his welfare कौरवाः इति वदतु सरलं भवति कौरवाः अर्जुनस्य सामर्थ्यं कौरवाः न कर्णः अर्जुनस्य सामर्थ्यं निन्दितवान् उत्तमम् अग्रिमं वाक्यं नीतवान् नीतवती बालिका
लेखनीः नीतवती। उत्तमं। द्वितीया विभक्तिः बहुवचनं लेखनीः। उत्तमम्। अग्रे। बालकाः क्रीडाङ्गणे क्रीडितवन्तः। हम्म। अध्यापिका गृहकार्याणि अभ्यासकार्याणि दृष्टवती। उत्तमं। साधु। इदानीं शत्रुप्रत्ययान्तानि रूपाणि लिखामः। राधिका भगिनी रूपाणि वदतु, तदनन्तरं वाक्यरचनां। खादन् खादन्ति। पुल्लिङ्गे किं भवति? खादन्। खादन् खादन्ति। उत्तमम्। हरन् हरन्ति। निन्दन् निन्दन्ति। नयन् नयन्ति। क्रीडन् क्रीडन्ति। पश्यन् पश्यन्ति। वाक्यरचनां करोतु। अहं भोजनं खादन्ति दूरदर्शनं पश्यामि। एवं वा? तथा न कर्तव्यम्। अस्तु। अग्रे। संस्कृतपाठं लिखन्ति। भवतु नाम। द्वितीयं वाक्यं हरन् हरन्ति। कर्मकरः अല്ല कर्मकरी वस्त्रं हरन्ति महोदय धावति। धावति। किमपि क्रियापदं धावति। अस्तु। यजमानः तिष्ठनं कर्म सेवकम् ಆಗ್ತದ ಮहोदय तिष्ठनं सेवकनं एकनिमिषं मन्दं मन्दं। यजमानः तिष्ठन्तं सेवकं। तिष्ठन्तं सेवकं निन्दन् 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 करोति। निन्दन् करोति। निन्दन् करोति इति सम्यक् नास्ति। निन्दन् किमपि अन्यं कार्यं करोति। तद् अन्यं कार्यं किं करोति? निन्दन् गच्छति। निन्दन् गच्छति। एकनिमिषं सर्वे अत्र स्थगनं कुर्वन्तु। भगिनी अधुना एकं पदम् उक्तवती, यजमानः। कः अस्य पदस्य अर्थः? यजमानन्। इदानीं संस्कृतभाषायां यजमान कः इति पश्यामः। कन्नडभाषायाम् ओनर् इति अर्थः। अत्र कः अर्थः इति पश्यामः। इदानीं यागे यः अध्यक्षत्वेन यागं करोति सः यजमानः। केवलं यागे मुख्य अधिकारः यस्य भवति स भवति यजमानः। अतएव रूपं सोमयाजी तत्सर्वम् अस्ति। किन्तु कन्नडभाषायां तेलुगुभाषायां यजमान नाम ओनर् इति सर्वत्रापि प्रयोगः भवति। अंगडी ओनरु यजमान, मने ओनरु यजमान। किन्तु केवलं यागे कन्नडभाषायां दोषः नास्ति, किन्तु संस्कृतभाषायां दोषः अस्ति। यः यागं करोति हेड् प्रीस्ट् इति सः एव यजमानः भवति।
ಹೆಡ್ ಪ್ರೀಸ್ಟ್ ಇತ್ಯಪಿ ನ. ಇದಾನೀಂ ಯಾರ ಹೆಸರಲ್ಲಿ ಈ ಯಾಗ ಮಾಡ್ತಿದ್ದಾರೋ, ಯಾವ ಹೆಸರಲ್ಲಿ ಹೋಮ ಮಾಡ್ತಿದ್ದಾರೋ ಅವನಿಗೆ ಯಜಮಾನ ಅಂತ ಹೆಸರು ಬರುತ್ತೆ. ಇಲ್ಲಿ ನೋಡಿ ಸ್ಪಷ್ಟವಾಗಿ ಹೇಳಿದ್ದಾರೆ, ಮುಖ್ಯ ಅಂದ್ರೆ ಅದು. ಬಟ್ ಯಜಮಾನ ಮುಖ್ಯ ಪುರುಷ ಇನ್ ಅರ್ಥದಲ್ಲಿ ಗೌಣ ಪ್ರಯೋಗ, ಅಷ್ಟು ಪ್ರಯೋಗ ಮಾಡಲ್ಲ. ಇದೇ ಮುಖ್ಯ ಪ್ರಯೋಗ. ಯಾಗ ಮಾಡುವವನು, ಯಾಗ ಮಾಡಿ ಅದರ ಫಲವನ್ನು ಅನುಭವಿಸುವವನು. ಇದಾನಿಂ ಪುತ್ರ ಕಾಮೇಷ್ಟಿ ಯಾಗವನ್ನು ಯಾರು ಮಾಡಿದ್ರು? ಋಷ್ಯಶೃಂಗ. ಋಷ್ಯಶೃಂಗ. ಬಟ್ ಆ ಯಾಗಕ್ಕೆ ಯಜಮಾನ, ಹೂ ಇಸ್ ದ ಯಜಮಾನ ಆಫ್ ದಟ್ ಯಾಗ? ದಶರಥಃ. ದಶರಥಃ ಪುತ್ರ ಕಾಮೇಷ್ಟಿ ಯಾಗಸ್ಯ ಯಜಮಾನಃ. ಋಷ್ಯಶೃಂಗಃ ತತ್ರ ಸಹ ಋತ್ವಿಕ್ ಯಹ ಯಾಗಂ ಕರೋತಿ. ಯಾಗಸ್ಯ ಫಲಂ ಕಹ ಪ್ರಾಪ್ನೋತಿ? ಯಜಮಾನಃ ಏವ ಯಾಗಸ್ಯ ಫಲಂ ಪ್ರಾಪ್ನೋತಿ. ಅತಃ ಯಜಮಾನಃ ಇತಿ ಯಹ ಯಾಗಂ कारयति, ಯಾಗಸ್ಯ ಅಧಿಕಾರಿ ಅಸ್ತಿ, ಸಹ ಏವ ಯಜಮಾನಃ. ಇದಾನಿಂ ಪ್ರಶ್ನಃ, ಸರಿ ಓನರ್ಗೆ ಏನ್ ಪದ ಯೂಸ್ ಮಾಡಬೇಕು? ಒಂದು ಕಂಪ್ನಿಗೆ ಓನರು, ಅದಕ್ಕೆ ಸಂಸ್ಕೃತ ಭಾಷೆಯಲ್ಲಿ ಸ್ವಾಮಿ. ಸ್ವಾಮಿ. ಬಟ್ ಸ್ವಾಮಿ ಅನ್ನೋದು ಕನ್ನಡದಲ್ಲಿ ಪಿಕ್ಚರ್ ಅಲ್ಲಿ ಯಾರಿಗೆ ಉಪಯೋಗಿಸ್ತಾರೆ? ಸನ್ಯಾಸಿಗಳಿಗೆ. ಮತ್ತೆ ಸ್ವಾಮಿ ಇತ್ಯುಚ್ಯತೆ. ಹೆಂಡತಿ ಗಂಡನ್ಗೆ ಸ್ವಾಮಿ ಅಂತ. ಇದು ಸ್ವಲ್ಪ ಓಲ್ಡನ್ ಕನ್ನಡ ಪಿಕ್ಚರ್ ಅಲ್ಲಿ, ಇವಾಗ ಪುರಂದರ್ ದಾಸ್ ಕನ್ನಡ ಪಿಕ್ಚರ್ ನೋಡಿದ್ರೆ, ದೇರ್ ಯು ವಿಲ್ ಸಿ ದಟ್ ದ ವೈಫ್ ಇಸ್ ಅಡ್ರೆಸಿಂಗ್ ದಿ ಹಸ್ಬೆಂಡ್ ಆಸ್ ಸ್ವಾಮಿ. ಬಟ್ ಇಫ್ ಯು ವಾಂಟ್ ಟು ಸೇ ದಿ ಓನರ್, ದೆನ್ ಯು ಕ್ಯಾನ್ ಸೇ ಅಧಿಪತಿ ಅಥವಾ ಸ್ವಾಮಿ, ನಾಯಕಃ, ಪ್ರಭುಃ इति एतानि नामानि सन्ति. किन्तु अत्र यजमानः इति नाम नास्ति. यजमानः इति यः यागं करोति. कन्नड भाषायां साधु, संस्कृत भाषायाम् असाधु. Because Radhika Bhagini used this word, we all got an opportunity to learn about this. Nice. So just remember, Dasharatah Yajamanah सः एव यागस्य फलं प्राप्नोति. सम्यक् भगिनी, अवशिष्टानि वाक्यानि वदतु. नयन्, नयन्ति. अहं सुन्दराणि पुष्पाणि नयन्ति मन्दिरं गच्छति, मन्दिरं गच्छामि. साधु. अग्रे. बालकः. बहुवचने वाक्यरचनां करोतु. बालकाः क्रीडन्तः संस्कृताभ्यासं कुर्वन्ति. संस्कृताभ्यासम् उत्तमम्. अन्तिमं वाक्यम्. अभ्यासं कुर्वन्ति. उत्तमम्. जनाः पश्यन्तः वार्तालापं कुर्वन्ति. किं पश्यन्तः वार्तालापं कुर्वन्ति? दूरवाणी यन्त्रं, मोबैल् फोन्, जङ्गमदूरवाणी यन्त्रं, चलनदूरवाणी यन्त्रम्. अस्तु, सम्यक्. इदानीम् अन्तिमं कुर्मः. तत् रूपालक्ष्मी भगिन्याः अवकाशः भवति. तुमुन्. अहं किमर्थम् I have changed the order. Did you understand why I changed the order? All these are which prayoga? कर्तरि प्रयोग महोदय. कर्तरि प्रयोग. All kartari if we do once, then we can think karmani separately. So lat, rut, kavadu, shatru, all are kartari prayoga. Let that section get clear for us. Then Sunday we will do karmani prayoga. So Bhagini, Rupa Lakshmi Bhagini, tumun प्रत्ययान्तस्य रूपाणि वदतु. पुस्तकं दृष्ट्वा एव वदतु, चिन्ता नास्ति. खाद् तुमुन् किं भवति? खादितुं. खादितुं. ऋतुं. हर्तुं.
हर्तुं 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 निन्दितुं नीतुं नीतुम्मा नेतुम्मा नेतुं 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 क्रीडितुं द्रष्टुं द्रष्टुं ವಾಕ್ಯ ಹೇಳ್ತೀರಾ 6 ವಾಕ್ಯಗಳು ಅದಾದ್ಮೇಲೆ ವಿಲ್ ಕನ್ಕ್ಲೂಡ್ ದ ಸೆಷನ್ खादितुं मम अद्य पोलिकां खादितुम् इच्छामि अहम् अद्य पोलिकां sorry. खादितुम् इच्छामि मम इति न अहम् उत्तमं द्वितीयं वाक्यं चोरः मम स्यूतं हर्तुं गच्छति अथवा मम स्यूतं हर्तुं रात्रौ मम गृहम् आगच्छति मास्तु मास्तु चोरः गृहं न आगच्छतु अस्तु वाक्यं सम्यक् अस्ति किन्तु देवताः अस्माकं वाक्यानि शृण्वन्ति तथा वाक्यम् अस्ति चेत् देवताः तथास्तु इति वदन्ति तर्हि चोरः आगच्छति चेत् तर्हि कष्टं किल अतः एवं वदतु भगवान् श्रीकृष्णः मम हृदयं हर्तुम् आगच्छति चित्तचोरः किल सः पासिटिव् निन्दितुं निन्दितुं प्रतिदिनं जनाः नेतान् निन्दितुम् इच्छति तत्र वाक्यं सम्यक् एव नेतान् इति मास्तु नायकान् इति वदतु ओके नायक इदानीम् अन्येषां कृते अयं प्रश्नः ऋकारान्तं तर्हि द्वितीया विभक्ति बहुवचनं रूपं किं भवति नेतारं नेतॄन् अतः अहम् उक्तवान् नायकः अथवा नायकान् इति अकारान्तं पदम् इतोपि सरलम् अस्ति नायकान् नेतॄन् द्वितीया विभक्ति बहुवचनं जनाः प्रतिदिनं नेतॄन् निन्दितुम् इच्छन्ति अथवा नायकान् निन्दितुम् इच्छन्ति सम्यक् क्रीडितुं अहं मैसूरु नगरे शाटिकां नेतुं गच्छामि सम्यक् अस्ति नगरे शाटिकां नेतुं गच्छामि क्रीडितुं छात्राः सायंकाले ಅಂದ್ರೆ सायंकाले क्रीडितुम् इच्छन्ति गच्छन्ति क्रीडितुम् इच्छन्ति
इच्छन्ति। अस्तु, अन्तिमं द्रष्टुं। भवती जीवने किं द्रष्टुम् इच्छति? अहं जीवनकाले मानससरोवरं द्रष्टुम् इच्छामि। उत्तमं, देवताः उक्तवन्तः तथास्तु इति। धन्यवादाः। तर्हि अत्र कश्चन अभ्यासः अस्माकम् अभवत्। अत्र स्थगनं कुर्मः, समयः अपि अतीतः। वाक्यरचनायाः अभ्यासः उत्तमः। वाक्यरचनायाः अभ्यासेन एव संस्कृतेन चिन्तनं भवति। नो चेत् सुभाषितं पठतु, पुस्तके यदस्ति तत् पठतु, शब्दरूपाणि पठतु। वाक्यरचना चिन्तनीयं, संस्कृतेन चिन्तनीयं। का विभक्तिः, किं वाक्यं, किं पदम्। अतः वाक्यरचनायाः अधिकं प्रयोजनं भवति। उत्तमं। तर्हि अस्माकम् अग्रिमः पाठः भवति भानुवासरे, यथा पूर्वं 2:00 सार्धत्रिवादनपर्यन्तम्। अधुना मङ्गलश्लोकम् उक्त्वा अहं पाठं समापयामि। अभ्यासकार्यं भवन्तः इच्छन्ति चेत् द्वितीयम् अभ्यासकार्यम् अस्ति, वाक्यानि रचयन्तु। यानि रूपाणि अस्माभिः लिखितानि, तत्र लट्, लृट्, क्तवतु, शत्रु, पुनः तुमुन्, 10 वाक्यानि। सर्वेषां क्रियापदानां प्रयोगेण 10 वाक्यानि, किमपि 10 वाक्यानि लिखन्तु। पुनश्च तत् अङ्गं नैव, किं प्राज्ञः धनानि जीवितम् उत्सृजेत्, तस्य सुभाषितं पुनश्च अन्वयं सम्यक् परिशीलनं कुर्वन्तु उभयोः। अस्तु, तर्हि मङ्गलश्लोकं वदामि, तदनन्तरं पाठस्य समाप्तिः भवति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादाः मित्राणि।